नमस्ते। श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रे मे त्वत्सन्धिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव विदन्वतोऽस्य भक्त्यैव देवनचिरादभृताः प्रसादम् येनास्य याचनमृते प्यभिरक्षणार्थं चक्रं भवान् प्रदिततारसहस्रधारम् सत्वादशीव्रतमथो भवदच्च नाथं वर्षन्दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती विसृजन् मन्दं जगाम यमुनान् नियमान् विधास्यन् कृत्यां च तामसि धरां भुवनं दहन्तीं अग्रे धिवीक्ष्य नृपतिर्न पदाच्चकं ते त्वद्भक्तबाधमधिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन्मुनिमन्वभावीत् धावन्नशेषभुवनेषु भियासपश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कःकालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्यमुनिन्नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्बोध्य साधु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि गृहं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। उत्तमं भगिनी, नैस चैंटिंग, धन्यवाद है। नमस्ते भगिनी, नमस्ते भगिनी। नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानं वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रे मे
त्वत्संगिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देवन चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुव्रतश्च सनृपेण परार्तिशीलः मन्दञ्जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदाद्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान् कृत्याम् कृत्याञ्च तामसिधराम् भुवनम् दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलम् शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानह मृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यं वरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिव् विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतो भूत् सायुज्यमापच समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते यस् उत्तमं भगिनी वेरि नैस् चाण्टिङ्ग् नमस्ते भगिनि नमस्ते भगिनि वन् सेकेण्ड् भगिनि अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र न भागजातना भागनामक नरेन्द्रसुतोऽम्बरीषः सप्ताणवावृतमही दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देवन चिरादवृथा प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम्
वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतिर्विचन्दन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तु व्रतश्च सन्द्रिपेण परार्तिशीलः मन्दं जगामयमुना नियमान् निधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षित्यं क्रुधो धृतजटो विततान कृत्याम् कृत्यां च तामसि धरां भुवनन्दहन्तीम् अग्रेऽभिवीक्ष नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्मधावीत् धावन्न शेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानः मृषे ननु भक्तदासः नानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिशोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषि विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते वेरी नाइस चैंटिंग भगिनी उत्तमं धन्यवादः थैंक यू धन्यवाद धन्यवाद यस नमस्ते महोदय अनम्यूट பண்ணிக்கோங்க महोदय नमस्कार नमस्कार अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकं अम्बरीशोपाख्यानं वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्रसुदोऽम्बरीषः सप्तानवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोष्य
भक्त्यैव देवन चिराद वृथा प्रसादम् येनाश्य याचन मृतेभ्य विदक्षिणातम् चक्रम् भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनाथम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतिवितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारनदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तु वृतश्च स नृपेण परातिशीलः मन्दं जगामयमुना नियमान् विधास्यन् राज्ञाथ पारन मुहूर्त समाप्तिके खेदात् वारैव पारनमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याम् कृत्यां च तामसिथरां भुवनन्दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदा च कम्पे त्वद्भक्तपाथमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमदिलङ्घयतीत्यपास्तः सर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनुभक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत्तमेत्य मुनिना स गृहीतपादः राजापश्रुत् भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदा दक्षिलाशिषोष्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुदमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं तवि स्वयं त्वयि ततो पितृढं रथोऽभूत् सायुज्यमाप च समां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन् नमस्ते. यस् वेरि एनर्जेटिक् चाण्टिङ्ग् महोदय. ओन्ली द आस् यूशुवल् दट् साश डिफ़रेन्सस् आर् सीन् इन् सम् प्लेसस् दट् यू जस्ट् टेक् केर् महोदय. दट् इस् इन् सेकेण्ड् श्लोक फस्ट् लैन् यू चाण्ट् महोदय. सेकेण्ड् श्लोक फस्ट् लैन् प्रीतये सकलमेव वितन्वतोस्य. Now it is correct. First time I heard vatosya. Sha heard. Now you chanted correctly. And the third pada of the same shloka, Mahodaya. Yenasya, that one. Same shloka. Yenasya yachana mritepya bhirakshinatham. Bhirakshanatham. Bhirakshanatham. Yes, that one. No? Rakshi, I hear as Raksha. Then third shloka, first pada. Tadvadasi vratamatho bhavadarchanatham. Dvadashi, only Sha, only you are chanting there, no? Yes, Dvadashi. Yes, okay. Then last pada, Pujan. Same shloka. Same shloka. Pujan. पूजान् द्विजेषु
विसृजन पाशु षष्ठी कोठिम. Yes, Uttama Mahodaya. First time, maybe in the starting of this, in the flow that were the Pasu and Sashti that were here, Sa, now you chanted correctly. Then sixth shloka, second pada. Fifth shloka, second pada. Varaiva paranamakari bhavat. Not to the fifth, sixth. Number sixth shloka, sir. Sixth shloka, second pada. Okay. अग्रे विवीक्ष्य निपतीर्ण पदाच कंपे. निपतीर्ण इज दीर्घ बट निपतीर्ण ओनली देयर. अग्रे विवीक्ष्य निपतीर्ण पदाच कंपे. करेक्ट महोदय. देन नाइंथ श्लोक द सेम साशा डिफरेंस थर्ड पद. थर्ड पद चक्रे गते मुनिरधा तक्षिलाशिशोस्मै. Now correct. Shishosmai. She, sho, both are sha. She. Sa only. So first she time all came my. As shishosmai. Now okay. Shishosmai. Correct. Only the main correction is in the third pada of this one. Bhirakshi. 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 Bhirakshanath. Patirna. Patirna. That one. Okay. Okay. Yes. Uttama. Dhanyavad. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानं वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमही दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थ पारण दिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तु वृतश्च स नृपेण परार्तिशीलः मन्दं जगामयमुनान् नियमान् विधास्यन् राज्ञार्थ पारण मुहूर्त समाप्ति खेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याम् कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदा च कम्पे त्वद्भक्तबाधमभवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः
राजा पसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयिततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते वेरी नाइस चैंटिंग बिगनी ओनली वन प्लेस क्लारिफिकेशन सिक्स्थ श्लोक थर्ड पद अलोन ओके त्वद्भक्त बाधम अभिवीक्ष सुदर्शनन्ते यस उत्तम बिगनी नाइस धन्यवाद धन्यवाद नमस्ते भगिनी नमस्ते भगिनी नमस्ते ओम श्री गुरुभ्यो नमः हरिः ओम अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकं अम्बरीशोपाख्यानं वैवस्वताख्यमनुपुत्र नभाग जातनाभाग नामक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतं महीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नं त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत् प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देवन चिराद् भृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दथौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती व्रतन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थ पारण दिने भवदर्चनान्ते दुर्वास सास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सनृपेण परार्थिशीलः मन्दञ्जगामयमुनान् नियमान् विधास्यन् राज्ञ्याथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् कृतोद्धृतजटो विततान् कृत्याम् कृत्याञ्च तामसिधरां भव सॉरी कृत्याञ्च तामसिधरां भुवनन्दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वथा वीत दावन्नशेष भुवनेषु भिया सपश्यन् विश्वत्र चक्र
चक्रमपिते गतवान् विरिञ्चम् कः कालचक्रमति लङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनुभक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यम् याह्यं वरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजा पसृत्य भवदस्त्रमवसावनौषीत् चक्रे गते मुनिरदा दक्षिलाशिपा चक्रे गते मुनिरदा दक्षिलाशिपो शोष्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषि विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं सतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Yes, very nice chanting, Bhagini Uttamam. Only two places, third shloka, third pada. Patnya samam sumanasa mahatim vitanvan. So first time vritanvan I heard, now you chanted correctly. Oh. Then seventh shloka, first pada. Dhavan nashesha bhuvaneshu bhiyasa pashyan. Yes, Uttama Bhagini. That first Dha Mahaprana, first time I didn't hear, now you chanted. Huh? Yes, Dhanyavada Bhagini, Dhanyavada. Thank you. Dhanyavada. Thank you. Yes, Namaste Bhagini. Namaste Bhagini. Namaste. Om Shri Krishnaya Parabrahmane Namaha Atha Srimannarayaniyam त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्रतुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनास्तदैव प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभ्युथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सनृपेण परार्तिशीलः मन्दं जगामयमुनान् नियमान् विधास्यन्
राज्ञाथ पारण मुहूर्त समाप्ति खेदात् पारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्रुतजटो विततान कृत्यां च तामसि धरां भुवनन्दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावी धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानह मृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिव विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं व्रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते वेरी नाइस भगिनी उत्तम नाइस चैंटिंग धन्यवाद धन्यवाद भगिनी नमस्ते भगिनी नमस्ते भगिनी नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानं वैवस्यथाख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमयी दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्मतोऽस्य भक्त्येव देव न चिराद्भृता प्रसादम् येनास्य याचन मृते व्यभिरक्षणार्थं चक्रं भवान् प्रविदधार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महति वितन्मन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तौ ऋतश्च स नृपेण परार्तिशीलः मन्दञ्जगामयमुना नियमान् विदास्यन् राज्ञाथ पारण मुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो क्रुधो
क्षिप्यन् क्रुधो द्रुतझटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रे विवीक्ष्य नृपतिर्न पदा च कम्पे त्वद्भक्तभादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्मधावीत् धावन्नशेषभुवनेषु भिया सपश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चं कक्कालचक्रमतिलङ्घयतीत्य पास्तः शर्वयौ स च भवन्तमवन्ततैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोच्छे भवानहं मृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याहं भरीश पदमेव भजेति भूमन् तावत् समीत्य मुनिना स्वगृहीत पादः राजाप्यसुत्य राजाप्यसूत्र भवदश्रम सावनौषीत् चक्रे गते मुनिरदा किलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च संशन् राजा प्रतीक्ष मुनिमेक समामनाश्वान् सम्भोज्य साधु तं ऋषि विसृजन् प्रसन्नं भुक्ता स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् स्वायुज्यमाप स च मां भवनेश पायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यनन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते. यस् वेरि नैस् चाण्टिङ्ग् भगिनि. ऐ विल् जस्ट् टेल् यू दट् जस्ट् यु रिपीट् दो श्लोकास फस्ट् श्लोक लास्ट् पाद त्वत्सङ्गिषु त्वयि च मग्नमना सदैव. அங்க வந்து த்வத் சங்கிஷு ஷூன்னு தீர்க்கமா சொல்ல வேண்டாம், சங்கிஷு அவ்வளவுதான், ஹரஸ்வாவா சொல்லுங்க அது. அதுக்கப்புறம் செகண்ட் ஸ்லோகால செகண்ட் பாதம் பக்தியேவ தேவன சிராத் ப்ருதா பிரசாதம். பக்தியேவ சொல்றேன் இல்லையா, பக்தி ஐவ ஐ தட் ஒன் அதை சொல்லுங்க திருப்பி. பக்தியேவ தேவன வித்தியாசமா கேட்டது, திருப்பி படிங்க கடைசி பாதா. அப்புறம் நைன்த் ஸ்லோகால ஃபர்ஸ்ட் பாதா. தாவத் சமேத்ய முனினா ஸ்வகிருஹித பாதஹ ஸ்வகிருஹித பாதஹ கிருஹி கிருஹி ஹீதம் தீர்க்கமா சொல்லணும். தாவத் சமேத்ய முனினா ஸ்வகிருஹித பாதஹ கேக்குறது ச கிருஹி சன்னு கேட்கணும். ஸ்வகிருஹித எஸ் பகினி. அதுக்கப்புறம் ஒன் சம்மர் ஒன் ஆர் டூ பிளேசஸ் ஐ மகப்ராணா ஜஸ்ட் மிஸ் ஆச்சு, அது மட்டும் கொஞ்சம் பார்த்துக்கோங்க. ஓகே பகினி. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानं वैवस्वताख्यमनुपुत्रन भागजातनाभागनामकनरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमही दयितोऽपि रेमे वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्
प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देवनचिरादभृथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततारसहस्रधारम् सत्त्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्तपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सर्पेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो विततान कृत्याम् कृत्यां च तामसिधरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नपदा च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयति लङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानः मृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीत पादः राजा पसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाधि दखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिर् विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च स मां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Yes, very nice chanting, Bhagini. So wherever you went differently, you yourself changed this time nicely. Only one place that Mahaprana was missing, that you just try one more time. Hmm? Okay. Fifth shloka, last pada. Two Mahapranas coming, no? That one. Kshipyan krudho dhrita jato vitatana krityam. Yes, uttamam bhagini. That one, krudho dhrita. Both the Mahapranas coming. So that is a little tricky place. That is the one. Yeah. Nice. Okay. Thank you, Bhagini. Dhanyavadha. Dhanyavadha.